अथ चतुर्थोऽध्यायः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान्मनवे प्राहं मनुरीच्वा कवे ब्रवीत्। एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले निहमहतं योगनष्ट परन्तपः। स एवायं मया तेद्धं योगप्रोक्तः पुरातन भक्तोऽसि मे सखा चेति रहस्यं ह्वैतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयं तोमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थं परन्तपः। अजोऽपि सन्नव्यय्यात्मा भूतानामीश्वरोऽपि सन् प्रकृते स्वामधिष्ठाय सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतं धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। वीतरागभया क्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः। ये यथा मां प्रपद्यन्तेस्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः। काङ्क्षन्तः कर्मणः सिद्धिं यजन्त इह देवता क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा। चातुर्वर्ण्यमया सृष्टं गुणकर्म विभागश तस्य कर्तारमपि मां विद्या कर्तारमव्ययम्। न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वतरं कृतं। किं कर्मेति कवयोऽप्यत्र मोहिता तते कर्म प्रवक्ष्यामि यज्ञत्वा मोक्ष्यसे शुभात्। कर्मणो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गते। कर्मण्ये कर्मये पश्येदकर्मणि च कर्मये स्वबुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत्। यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणां तमाहुः पण्डितं बुधाः। त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्येभिः प्रवृत्तोऽपि नैव किञ्चित् करोति सः। निराशीर्य च तीतात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते। गतासङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसा यज्ञेयाचरता कर्म समग्रं परिलीयते। वर्मार्पणं वर्महविर्वर्मग्नौ वर्मणाहुतं वर्मैव तेन गन्तव्यं वर्मकर्म समाधिना। देवमेवापरे यज्ञं योगिनं परिपासते वर्मग्नवपरे यज्ञं यज्ञेनैवोपजुह्वते। श्रोत्रादीनीन्द्रियाण्यन्ये सम्यमाग्निषु जुह्वति शब्दादीन् विषयान्यन्ये इन्द्रियाग्निषु जुह्वति। सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानति पीतेः। द्रव्ययज्ञस्तपोयज्ञ योगयज्ञस्तथा परे श्रद्धायज्ञ एतये शशितव्रतः। अपाने जुहति प्राणः प्राणिपानं तथा परे प्राणपानगतिं रुद्ध्वा प्राणायामपरायणः। अपरे नियताहार प्राणप्राणेषु जुह्वति सर्वप्येते यज्ञविदो यज्ञक्षेपितकल्मषा। यज्ञशिष्टामृतभुजो यन्ति वर्म सनातनं नायं लोकोऽस्ते यज्ञस्य कृतस्य कुतोऽन्यः कुरुषत्तमः। एवं बहुविधा यज्ञ वितता वर्मणो मुखे कर्मजान् विदितान् सर्वान्नेव ज्ञात्वा विमोक्षसे। श्रियन्द्रव्यमयादज्ञ ज्ञानयज्ञे परन्तपः सर्वकर्मखिलं पार्थं ज्ञाने परिसमाप्यते। तद्विद्धिं प्रणिपातेन परिप्रश्नेन सेवया उपदेच्छन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। यज्ञत्वा न पुनर्मोहमेव यस्यसि पाण्डव येन भूतान्यशेषेण द्रचयसि
द्रक्ष्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यो पापकृतम् सर्वज्ञान प्लवेनैव क्विज्जीर्णं सन्तरिष्यति यथैलासीं समिद्धोऽग्निर्भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते यथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धं कालेनात्मनि विन्दतिः शरदावल्लभते ज्ञानं तत्परं समितेन्द्रिय ज्ञानं लब्ध्वा परं शान्तिम् अचिरेणाधिगच्छति अज्ञश्चाश्रदधानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मना योगसन्न्यस्तकर्माणि ज्ञानसंच्छिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं हृत्थं ज्ञानशीलात्मनः छित्त्वैनं संशयं योगं मात्तिष्ठोत्तिष्ठ भारतः। ओम तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानकर्म संन्यास योगो नाम चतुर्थोऽध्यायः। हरे नमः।